ॐ नमो भगवते वासुदेवाय। दशमस्कन्धः। अथ पञ्चचत्वारिंशोऽध्यायः। श्रीशुक उवाच। पितरा उपलब्धार्थौ विदित्वा पुरुषोत्तमः मा भूदिति निजां मायां ततान जनमोहिनीम्। उवाच पितरा वेत्य साग्रजः सात्वतर्षभः प्रश्रयावनतः प्रीणन् नम्बतातेति सादरम्। नास्मत्तो युवयोस्तात नित्योत्कण्ठितयोरपि बाल्यपौगण्डकैशोराः पुत्राभ्यामभवन् क्वचित् न लब्धो दैवहतयोर्वासो नौ भवदन्तिके यां बालाः पितृगेहस्था विन्दन्ते लालितामुदाम्। सर्वार्थसम्भवो देहो जनितः पोषितो यतः न तयोर्याति निर्वेशं पित्रोर्मर्त्यः शतायुषा यस्तयोरात्मजः कल्प आत्मना च धनेन च वृत्तिं न दद्यात् तं प्रेत्य स्वमांसं खादयन्ति हि। मातरं पितरं वृद्धं भार्यां साध्वीं सुतं शिशुं गुरुं विप्रं प्रपन्नं च कल्पो बिभ्रच्छ्वसन्मृतः तन्नावकल्पयोः कंसान् नित्यमुद्विग्नचेतसोः मोघमेते व्यतिक्रान्ता दिवसा वामनर्चतोः। तत्क्षन्तुमर्हतस्तात मातर्नौ परतन्त्रयोः अकुर्वतोर्वां शुश्रूषां क्लिष्टयोर्दुर्हिदा भृशम्। श्रीशुक उवाच। इति माया मनुष्यस्य हरेर्विश्वात्मनो गिरा मोहितावङ्कमारोप्य परिष्वज्यापतुर्मुदाम्। सिञ्चन्तावश्रुधाराभिः स्नेहपाशेन चावृतौ न किञ्चिदूचतु राजन् बाष्पकण्ठौ विमोहितौ एवमाश्वास्य पितरौ भगवान् देवकीसुतः मातामहं तु ग्रसेनं यदूनामकरोन्नृपाम्। आह चास्मान् महाराज प्रजाश्चाज्ञप्तुमर्हसि ययाति शापाद् यदुभिर्नाशितव्यं नृपासने मयि भृत्य उपासीने भवतो विबुधादयः बलिं हरन्त्यवनताः किमुतान्ये नराधिपाः। सर्वान् स्वान् ज्ञातिसम्बन्धान् दिग्भ्यः कंसभयाकुलान् यदुविष्ण्यन्धकमधु दासार्ह कुकुरादिकान् सभाजितान् समाश्वास्य विदेशावासकर्षितान् न्यवासयत् स्वगेहेषु वित्तैः सन्तर्प्य विश्वकृत्। कृष्णशङ्कर्षणभुजैर्गुप्ता लब्धमनोरथाः गृहेषु रेमिरे सिद्धाः कृष्णरामगतज्वराः वीक्षन्तो हरः प्रीता मुकुन्दवदनाम्बुजं नित्यं प्रमुदितं श्रीमत् सदयस्मितवीक्षणम्। तत्र प्रवयसोऽप्यासन् युवानोऽतिबलौजसः पिबन्तोऽक्षैर्मुकुन्दस्य मुखाम्बुजसुधां मुहुः अथ नन्दं समासाद्य भगवान् देवकीसुतः सङ्कर्षणश्च राजेन्द्र परिष्वज्येदमुचतुः। पितर्युवाभ्यां स्निग्धाभ्यां पोषितौ लालितौ भृशं पित्रोरभ्यधिका प्रीति रात्मजे स्वात्मनोऽपि स पिता सा च जननी
यौ पुष्णीतां स्वपुत्रवत् शिशून् बन्धुभिरुत्सृष्टा न कल्पैः पोषरक्षणे यातयूयं व्रजं तात वयं च स्नेहदुःखितान् ज्ञातीन् वो द्रष्टुमेष्यामो विधाय सुहृदां सुखम् एवं सान्त्वय्य भगवान् नन्दं सव्रजमच्युतः वासोऽलङ्कारकुप्याद्यैरर्हयामास सादरम् इत्युक्तस्तौ परिष्वज्य नन्दः प्रणयविह्वलः पूरयन्नश्रुभिर्नेत्रे सह गोपैर्व्रजं ययौ अथ शूरसुतो राजन् पुत्रयोः समकारयत् पुरोधसा ब्राह्मणैश्च यथावद्दुजसंस्कृतिम् तेभ्यो दक्षिणा गावो रुक्ममालाः स्वलङ्कृताः स्वलङ्कृतेभ्यः सम्पूज्य सवत्साः क्षौममालिनीः याः कृष्णरामजन्मर्क्षे मनोदत्ता महामतिः ताश्चाददादनुस्मृत्य कंसेनाधर्मतो हिताः ततश्च लब्धसंस्कारौ द्विजत्वं प्राप्य सुब्रतौ गर्गात् यदुकुलाचार्यात् गायत्रं व्रतमास्थितौ प्रभवौ सर्वविद्यानां सर्वज्ञौ जगदीश्वरौ नान्यसिद्धामलज्ञानं गुहमानौ नरेहितैः अथो गुरुकुले वासमिच्छन्तावुपजग्मतुः काश्यं सान्दीपनिं नाम ह्यवन्ति पुरवासिनं यथोपसाद्य तौ दान्तौ गुरौ वृत्तिमनिन्दितां ग्राहयन्ता उपेतौ स्म भक्त्या देवमिवादृतौ तयोर्द्विजवरस्तुष्टः शुद्धभावानुवृत्तिभिः प्रोवाच वेदानखिलान् साङ्गोपनिषदो गुरुः सरहस्यं धनुर्वेदं धर्मान्यायपथांस्तथा तथा चान्वीक्षिकीं विद्यां राजनीतिं च षड्विधाम् सर्वं नरवरश्रेष्ठौ सर्वविद्याप्रवर्तकौ सकृन्निगदमात्रेण तौ सञ्जगृहतुर्नृप अहोरात्रैश्चतुःषष्ट्या संयत्तौ तावतीः कलाः गुरुदक्षिणयाचार्यं छन्दयामासतुर्नृप द्विजस्तयोस्तं महिमानमद्भुतं संलक्ष्य राजन् नतिमानुषीं मतिं सम्मन्त्र्य पत्न्या समहार्णवेमृतं बालं प्रभासे वरयां बभूवः तथेत्यथारुह्य महारथौ रथं प्रभासमासाद्य दुरन्तविक्रमौ वेलामुपव्राज्य निशीदतुः क्षणं सिन्धुर्विदित्वार्हणमाहरत्तयोः तमाह भगवानासु गुरुपुत्रः प्रदीयतां योऽसा विहत्वया ग्रस्तो बालको महतोर्मिणा समुद्र उवाच नैवाहार्षमहं देव दैत्यः पञ्चजनो महान् अन्तर्जलचरः कृष्ण शङ्खरूपधरोऽसुरः आस्ते तेनाहृतो नूनं तच्छ्रुत्वा सत्वरं प्रभुः जलमाविश्य तं हत्वा नापश्यदुदरेर्भकाम् तदङ्गप्रभवं शङ्ख
मादाय रथमागमत् ततः संयमनीं नाम यमस्य दयितां पुरीम् गत्वा जनार्दनः शङ्खं प्रदध्मौ सहलायुधः शङ्खनिर्हादमाकर्ण्य प्रजासंयमनो यमः तयोः सपर्यां महतीं चक्रे भक्त्युपबृंहिताम् उवाचावनतः कृष्णं सर्वभूताशयालयं लीलामनुष्य हे विष्णु युवयोः करवामकिम् श्रीभगवानुवाच गुरुपुत्रमिहानीतं निजकर्मनिबन्धनम् आनयस्व महाराज मच्छासनपुरस्कृतः तथेति तेनोपानीतं गुरुपुत्रं यदुत्तमौ दत्त्वा स्वगुरवे भूयो वृणीष्वेति तमूचतुः गुरुरुवाच सम्यक् सम्पादितो वत्स भवद्भ्यां गुरुनिष्क्रयः को नु युष्मद्विधगुरोः कामानामवशिष्यते गच्छतं स्वगृहं वीरौ कीर्तिर्वामस्तु पावनी छन्दांस्य यातयामानि भवन्त्विह परत्र च गुरुणैवमनुज्ञातौ रथेनानिलरङ्घसा आयातौ स्वपुरं तात पर्जन्यनिनदेन वै समनन्दन् प्रजाः सर्वा दृष्ट्वा रामजनार्दनौ अपश्यन्त्यो बहवहानि नष्टलब्धधना इव। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गुरुपुत्रानयनं नाम पंचचत्वारिंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।